गुरुभ्यो नमः। हरिः ॐ। ॐ अग्निमीळ पुरोहितं यज्ञस्य देवमृत्विजम् होतारं रत्नधातमम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि। तन्मामवतो तद्वक्तारमवतो अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्तिः शान्तिः शान्तिः। ॐ प्रातरग्निं प्रातरिन्द्रगं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिम् प्रातः सोममुत रुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम। वयं पुत्रमदितेर्यो विधर्ता आर्द्रश्चिद्यं मन्यमानस्तुरश्चित् राजा चिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधः भगेमान्धियमुदवदन्नः भगप्रणो जनयगोभिरश्वैः भगप्रणृभिर्नृवन्तः स्याम उदेदानीं भगवन्तः स्याम उत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयं देवानागुं समतो स्याम भग एव भगवागुं अस्तु देवाः तेन वयं भगवन्तः स्याम। तन्त्वा भग सर्व इज्जो हवीमि स नो भगपुर एता भवेह समध्वरा योषसो नमन्ता दधिक्रावे वशुचये पदाय अर्वाचीनं वसुमिदं भगन्नः रथमिवाश्वावादिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासः वीरवतीः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपेनाः यूयं पात स्वस्तिभिः सदा नः। ॐ सप्रथसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम्। अहे बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः रचः सामानि यजोगुंषि। सा हि श्रीरमृता सताम्। ॐ शान्तिः शान्तिः शान्तिः। ॐ स्वस्ति।